येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रोत्रारन्ते चरणैर्गुण्यैर्महर्षिभिर्हर्दिवं तुष्टूयमानोऽप्य गुणो विभुर्विजयतेतराम्। बिभ्राट् भाः धूः विद्युत् ऊर्क् पूः एतावत् पर्यन्तम् अस्माभिः चर्चितं प्राजभासधुर्विद्युदोर्जि पृजुग्रावस्तुवः पिप् इति सूत्रे तावत् पर्यन्तम् अस्माभिः ह्यः चर्चितमस्ति। ततः वयम् अग्रे गच्छामः। तत्र पश्यतु एतावत् पर्यन्तम् अभवत्। एतद् विभ्राट् अभवत् भाः भासौ भाः भासौ भासः धूः धुरौ धुरः विद्युत् ऊर्क पूः पुरौ पुरः। दृशिग्रहणस्य अपि अपकर्षात् जवतेः दीर्घः। अग्रिमं सूत्रम् अस्ति अन्येभ्योऽपि दृश्यन्ते इति अग्रिमम् एकं सूत्रमस्ति। अन्येभ्योऽपि दृश्यते इति सूत्रमस्ति। तस्मात् सूत्रात् दृशिग्रहणस्य दृश्यते इत्यस्य अपकर्षणं करोति। अपकर्षणं कृत्वा ग्रन्थकारस्य कथनमस्ति दृशिग्रहणस्य अपि अपकर्षात् जवतेः दीर्घः दीर्घः निपात्यते। जू धातु वयं पूर्वमेव उक्तं सौत्रधातुः अस्ति। जू धातु इतः पूर्वमपि वयं चर्चां कृतवन्तः। जू इति धातु गणपाठे नास्ति, सौत्रधातुः अस्ति। तर्हि तत्र किमस्ति अग्रिमसूत्रमस्ति अन्येभ्योऽपि दृश्यते। अन्येभ्योऽपि दृश्यते इति सूत्रात् दृश्यते इत्यस्य अपकर्षणं क्रियते। अपकर्षणं करोति चेत् तस्य फलं भवति अर्थात् सूत्रे न उक्तं परन्तु लोके दृश्यते तादृशरूपाणामपि सिद्धिं कर्तुं वयं शक्नुमः। सूत्रेण सिद्धं नास्ति परन्तु लोके दृश्यते तथा प्रयोगाः। तर्हि तादृश यदा सूत्रेण विधानं कर्तुं न शक्नोति तादृशशब्दानां स्वीकृति दृश्यते इति कारणेन दृश्यते इति अपकर्षणेन शक्यते इति तस्य लाभः। तर्हि तस्य एकम् उदाहरणमस्ति जूः इति। जूः इति प्रयोगः लोके दृश्यते। तत्र लोके जूः इति प्रयोगः दृश्यते परन्तु जू इत्यस्य दीर्घविधानं कुत्रापि सूत्रद्वारा नास्ति। जूः इत्यस्य दीर्घविधानं कुत्रापि सूत्रद्वारा नास्ति। तस्मात् तत् कथं दृश्यते इति अपकर्षणेन तत्र गणपाठे अपठित सौत्रधातुः अस्ति जु। तस्य प्राजभासधुर् इति सूत्रेण किप् प्रत्ययः भवति। तर्हि जु इत्येव अवशिष्यते। तर्हि अत्र दृश्यते इति अपकर्षणेन तत्र दीर्घः निपात्यते। तर्हि एवं जू इति दीर्घान्तशब्दः भवति। तस्मात् सुप्रत्ययरुत्ते विसर्गे जूः इति रूपसिद्धिः भवति इति तस्य लाभः। जूः इति सिद्धिनिमित्तं दृश्यते इति अपकर्षणं करोति, तेन जवतेः दीर्घः भवति। अर्थात् लोके ये प्रयोगाः दृश्यन्ते तस्य साधुताम् एवमेव वयं कल्पयामः इति तस्य आशयः। तर्हि तत्र तावदेव तस्मिन् विषये वक्तव्यमस्ति। उत्तरसूत्रादिति अत्र व्याख्यानमेव शरणम्। अत्र किमपि अन्यत् किमपि नास्ति, व्याख्यानमेव शरणमस्ति। तत्र जू धातोः क्युपि दीर्घः साधयितुम् आह दृशिग्रहणस्यापि अपकर्षादिति। तर्हि तत्र विशेषतया तत्र धातु इति जू भवति। जू धातु भवति, सौत्रधातुः अस्ति, गणपाठे नास्ति जू। तस्मात् किप् सर्वलोपी तर्हि जू इत्येव भवति।
सुप्रत्ययः सुप्रत्ययः जु इत्यस्य अनेन नियमेन यदा दृश्यते इति अपकर्षणेन अत्र एतस्य दीर्घः तर्हि जू इति भवति सकारस्य पुनः ऋत्वे अनन्तरं विसर्गे अनन्तरं जूः इति रूपं भवति जूः इति रूपं भवति जूः इति रूपं भवति एवं तस्य दीर्घसिद्धिनिमित्तम् एतद् अपकर्षणम् इति तस्य आशयः तदेव दृशिग्रहणस्य अपकर्षात् जवतेः दीर्घः इति जवतेः दीर्घः इति तत्र तस्य आशयः तावदेव तत्र वक्तव्यमस्ति अग्रे अग्रे गच्छामः वयं ग्रावशब्दस्य धातुना समासः सूत्रे निपात्यते कारण तत्र ग्रावः इति शब्दः ग्रावशब्दस्य धातुना सह समासः पश्यतु ग्रावशब्दस्य धातुना सह समासः सूत्रे निपात्यते निपातितमस्ति अत्र समासः निपातितः ग्राव ग्राव इत्युक्ते पाषाणः मूर्ति इत्यादि अर्थः यदा अथवा सोमाभिषव साधनं तत्र सोमस्य कृते सोमस्य अभिषवं करोति तस्य कृते यत् पाषाणघण्टः भवति तत्र यदा तस्य रसनिष्कासनाय तद् वस्तुतः ग्रावः इत्युच्यते ग्रावः इति ग्रावस्य स्तुतिं करोति इति ग्रावस्तुत् ग्रावः नाम पाषाणघण्टः मूर्तिः इत्यादि अर्थः तत्र सोमाभिषवार्थं यत् पाषाणस्य साधनस्य उपयोगं करोति तदपि ग्राव इत्येव भवति यज्ञेषु ग्रावस्तुति इति अस्ति ग्रावस्य स्तुतिमपि करोति तर्हि तत्र ग्रावन् इति शब्दः भवति ग्रावन् इति शब्दात् ष्टुन्यस्तुतौ ग्रावन् इति शब्दः तत्र कथं भवति इति पश्यामः ग्रावन् इति भवति ग्रावन् इति भवति ग्रावं दं स्तुवति अं प्रत्ययः भवति अत्र अलौकिकविग्रहः ष्टुन्यधातु ष्टुन्यधातोः स्तु इति अवशिष्यते तत्र किप् प्रत्ययः भवति अनेन सूत्रेण एवम् अलौकिकविग्रहः भवति एवम् अलौकिकविग्रहः भवति अलौकिकविग्रहे सति तत्र किं भवति किप् पूर्व तत्र किप् प्रत्ययः भवति अत्र निपातनात् समासः अपि भवति निपातनात् समासः भवति चेत् अम् इत्यस्य लोपः भवति तर्हि किं भवति ग्रावन् स्तु इत्येव भवति किप् सर्वलोपी तस्य लोपः भवति न लोपप्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः भवति तर्हि ग्रावस्तु इति भवति ग्रावस्तु इति भवति तत्र किप् अस्ति ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तत्र तुकागमः भवति स्तुतः स्तुतः तुकागमः भवति चेत् किं भवति ग्रावस्तु इति भवति खलु तुकागमः तर्हि मिलित्वा ग्रावस्तुत् इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययः भवति सुप्रत्ययस्य तत्र पुनः किं भवति हल्ङ्याभ्यो दीर्घासुधिस्य प्रक्तं हल इति सूत्रेण तस्य लोपः भवति तर्हि ग्रावस्तुत् इति तत्र ग्रावस्तुत ग्रावस्तुतौ ग्रावस्तुतः इति सिद्धरूपं भवति ग्रावस्तुत् ग्रावस्तुतौ ग्रावस्तुतः इति सिद्धरूपं भवति एवम् एवम् एकं रूपं भवति ग्रावस्तुति तद् तस्मिन् प्रकरणे अन्तिमम् अस्ति तदेव ततः किप् ग्रावस्तुति तदनन्तरं वार्तिकमस्ति इति मन्ये अत्र न अन्येभ्योऽपि दृश्यते इति अग्रिमं सूत्रम् एतावदेव एतस्य सूत्रस्य विवरणमस्ति अन्येभ्योऽपि दृश्यते इति अन्येभ्योऽपि दृश्यते इत्युक्ते किप् प्रत्ययः इदानीं केचन धातवः निर्दिष्टाः सन्ति अत्र एतेभ्यः धातुभ्यः किप् प्रत्ययः भवति इति वयं दृष्टवन्तः अन्येभ्योऽपि दृश्यते इत्युक्ते अन्येभ्यः धातुभ्यः अपि तच्छील
तद्धर्म तत्साधुकारिषु कर्तृर्थुषु कर्तृर्थे किप् प्रत्ययः दृश्यते, देखा जाता है, दृश्यते इत्यर्थः। तत्र तथापि दृश्यते, अन्येभ्यः धातुभ्यः अपि दृश्यते। तत्पूर्वोक्तधातवः सन्त्येव, तद्विहाय अन्येभ्यः धातुभ्यः अपि दृश्यते। किं दृश्यते? किप् प्रत्ययः दृश्यते इति, तदा प्रयोगः दृश्यते इति आचार्यस्य कथनं। तदेव तत्र उक्तं मनोरमा काशिकं। काशिकायां किम् अस्ति इति एकवारं पश्यामः। अन्येभ्योऽपि दृश्यते, तत्र किप् इति अनुवर्तते। अन्येभ्यः अपि धातुभ्यः तच्छीलिकेषु किप् प्रत्ययः दृश्यते इति अस्ति। युक् अपि भवति कुत्रचित् सन्दर्भानुसारं, आतो युक्। तत्र अन्येभ्यः तथा विवरणम् अधिकं किमपि नास्ति। अन्येभ्योऽपि धातुभ्यः तच्छीलिकेषु किप् प्रत्ययः दृश्यते इति उक्तं। तत्र किञ्चित् एवमस्ति, तत्र कुत्रचित् सम्प्रसारणं भवति, कुत्रचित् दीर्घः भवति। तत्र तदग्रे अग्रे अहं वदामि। तत्र दृशिग्रहणं विध्यन्तरोपसग्रहार्थम् इति एकं वाक्यमस्ति। दृशिग्रहणं विध्यन्तरोपसङ्ग्रहार्थम् इति, तस्मिन् विषये अहं चर्चां करिष्यामि। ततः पूर्वं वयं किप् प्रत्ययः उदाहरणद्वयम् आरम्भे दत्तमस्ति, तत् प्रथमं पश्यामः। तदनन्तरं तस्य वाक्यविषये वयं चर्चां कुर्मः। अत्रापि एतद् वाक्यमस्ति, दृशिग्रहणं विध्यन्तरोपसङ्ग्रहार्थम् इति। तस्मिन् विषये अहम् एतदनन्तरं विवरणं करिष्यामि। प्रथमं तु चित् इति उदाहरणमस्ति। चित् एतदस्ति, चित्त भित् इति उदाहरणं। चित् धातु, चितिर्द्वैथीकरणे इति धातु अस्ति, वयं पूर्वं पठितवन्तः। चितिर्द्वैथीकरणे इति अस्ति खलु। करणे इति धातु अस्ति। पश्यतु, चिनति चिन्तः चिन्तन्ति इति उभयपदी अस्ति। उभयपदी अस्ति, चिन्ते चिन्ताते इत्यपि रूपमस्ति। तत्र उभयदापि तत्र रूपाणि भवन्ति। तत्र छिद् धातु, छिद् धातोः अर्थः द्वैथीकरणं, छिद् द्वैथीकरणे इति धातु। तर्हि तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु यदा यदा कर्तनं करोति खण्डनं करोति इत्यादि अर्थेषु तादृशः स्वभावः यस्य अस्ति, तादृशः इति छितिर् इति धातु अस्ति। मूलधातु छीदीर् इति धातु अस्ति। इर् इति इत्संज्ञा अस्ति, इर् इति इत्संज्ञा अस्ति। छित् इति अवशिष्यते, छित् इति अवशिष्यते। तत्र छित् धातोः अन्येभ्योऽपि दृश्यते इति सूत्रेण प्रक्रियां पश्यामः। कथं भवति? छित्, छित् धातु, छित् धातोः किप् प्रत्ययः, सर्वलोपी प्रत्ययः, ककारस्य संज्ञालोपः, इकारस्य लोपः, पकारस्य लोपः, वेरप्रकृतस्य इति वकारस्यापि लोपः। तेन कारणेन तत्र किम् अवशिष्येत? छित् इत्येव अवशिष्येत, रैट्? तस्मात् सुप्रत्ययः, प्रथम एकवचने सुप्रत्ययः भवति। छित्, छित् प्रत्ययः
हल्ङ्याभ्युत्सु दीर्घासु तिस्य पृक्तं हल् इति सूत्रेण तस्य लोपः भवति चेत् छित् इत्येव तत्र अवशिष्येत। छित् इति भवति। छित् इति भवति चेत् तत्र एवमस्ति वावसाने इति सूत्रेण चर्त्वं भवितुम् अर्हति। चर्त्वं भवति चेत् किं भवति? एवमपि रूपं भवति। छित् इत्यपि प्रथमा एकवचने रूपमस्ति। छिद इति दकारस्यापि जस्त्वरूपमपि अस्ति। छित्, छिद, छिदौ, छितः इति सिद्धरूपं भवति। छित् अथवा छिद, छिदौ, छितः इति रूपं भवति। एवमेवं भिदिर्, यदा छिदिर् इव अपरधातुः अस्ति कः? भिदिर्विदारणे। भिदिर्विदारणे इति धातु। वयम् इतः पूर्वं दृष्टवन्तः। भिदिर्विदारणे एतदेव धातुः अस्ति। भिदिर्विदारणे इति धातुः अस्ति। एतदपि वयम् इतः पूर्वं दृष्टवन्तः। समानार्थः, अधिकभेदः नास्ति। विदीर्णं करोति इत्यर्थे तत्र भिदिर्विदारणे इति धातु तत्रापि समानमेव अस्ति। तत्र छित् इत्यस्य स्थाने भिद इति करोति चेत् रूपं भवति। बस् एतावदेव अस्ति। भिद किप् तत्र पश्यतु, भिदस् एवं भवति। भिद इति भवति। भित् इत्यपि भवति। भित् इत्यपि भवति। एवं रूपं भवति। भित् अथवा भिद इति भवति। भित् इति चर्त्वं, जस्त्वे भिद, तदनन्तरं द्विवचनं तु भिदौ, बहुवचनं तु भितः। भित्, भिदौ, भितः इति सिद्धरूपं भवति। अर्थात् यस्य विदारणं स्वभावः अस्ति तादृशः इत्यर्थे कर्तृर्थे भिद इति शब्दः भवति। एतावदेव उदाहरणद्वयं तत्र दत्तं। तदनन्तरं किञ्चित् चर्चाविषयः अस्ति। दृशिग्रहणं विध्यन्तरोपसंग्रहार्थम्। अत्र दृश्यते इति प्रयोगः अत्र अस्मिन् सूत्रे अन्येभ्योऽपि दृश्यते इति सूत्रे दृश्यते इत्यस्य प्रयोगस्य कः लाभः? ग्रहणं क्युप् अतिरिच्य अन्य केचन विधयः अपि तत्र उपसंग्राहकाः सन्ति। अर्थात् इतोपि भवन्ति। क्वचित् दीर्घः, क्वचित् असम्प्रसारणं, क्वचित् द्वित्वं, क्वचित् ह्रस्वः इत्यपि अनेन सूत्रेण उद्दिश्यते। कुत्रचित् प्रक्रिया दृष्ट्या दीर्घः भवति, कुत्रचित् सम्प्रसारणं भवितुम् अर्हति परन्तु सम्प्रसारणं न भवति, कुत्रचित् द्वित्वं भवति धातोः, कुत्रचित् दीर्घः अस्ति तस्य ह्रस्वविधिः भवति। एतादृश विध्यन्तराणाम् उपसंग्रहार्थं दृशिग्रहणं कृतमस्ति सूत्रे इत्याशयः। अन्येपि चत्वारः विधयः एतेन सूत्रेण भवन्ति। तद् भिन्नभिन्नसम्प्रदाये भिन्नभिन्नस्थाने वार्तिकैः तद् निर्दिष्टमस्ति। तद् वयं पश्यामः अग्रे। तर्हि अत्र दृश्यते इति दृशिग्रहणं सूत्रे तस्य कः लाभः इत्युक्ते विध्यन्तरो उपसंग्रहार्थम् इति ज्ञातव्यम्। विध्यन्तरं नाम किमस्ति? अन्येके विधयः, कुत्रचित् दीर्घः, कुत्रचित् ससम्प्रसारणं, कुत्रचित् द्वित्वं, कुत्रचित् ह्रस्वः। तर्हि तत् कुत्र कुत्र भवति, कथं भवति इति वयम् इदानीम् उदाहरणद्वारा पश्यामः। तत्र प्रथमं तावत् तत्र वार्तिकमस्ति। किं वार्तिकमस्ति? क्युवचि प्रच्छायतस्तु कटप्रुजु श्रीणां दीर्घो असंप्रसारणं च इति वार्तिकम्। एतदेव वार्तिकम्। एतावत्पर्यन्तमस्ति वार्तिकद्वयं। किं किमस्ति? क्विपचि, क्युवचि प्रच्छायतस्तु कटप्रुजु श्रीणां दीर्घः असंप्रसारणं च इति तस्य अस्ति। तत्र किप् वचि इत्यादिना
उणादिसूत्रेण केषाञ्चित् सिद्धे तच्छीलादौ तृणा बाधा माभूदिति वार्तिके ग्रहणम् इति उक्तम्। तद् अनन्तरं चर्चां कुर्मः। तत्र एवमस्ति, वच प्रच्छ आयतपूर्वकस्तु कटपूर्वकपृ जु श्री एतेभ्यः षड्भ्यः धातुभ्यः तच्छीलादिषु अर्थेषु कर्तृर्थे क्युप् प्रत्ययः स्यात् इत्यर्थः इति सूत्रार्थः, वार्तिकस्य अर्थः। तत्र विशेषतया सूत्र एतस्य वार्तिकस्य अर्थः तु अत्र दत्तः नास्ति। एनिवे अहम् उक्तवान् तदेव। किमस्ति, किमस्ति एकवारं पश्यामः। वच प्रच्छ आयतपूर्वकस्तु कटपूर्वकपृ जु अनन्तरं श्री एतेभ्यः धातुभ्यः तच्छीलादिषु अर्थेषु कर्तृर्थे किप् प्रत्ययः भवति। तेन सह एतेभ्यः धातुभ्यः दीर्घः अपि भवति, संप्रसारणस्य अभावः अपि भवति। दीर्घः असंप्रसारणं च, संप्रसारणं न भवति, कुत्रचित् तत्र संप्रसारणं भवितुम् अर्हति, तदपि न भवति इति। तत्र उणादिप्रकरणे एतादृशम् एकं सूत्रम् अस्ति, सूत्रेण विधीयते। किवचि इत्यादि उणादिसूत्रमपि अस्ति। तर्हि उणादिसूत्रेण सिद्धे पुनः अत्र पुनः किमर्थम् एतस्य ग्रहणम् इति एकः प्रश्नः। किप् वचि इत्यादिना उणादिसूत्रेण केषाञ्चित् सिद्धे तच्छीलादौ तृणा बाधा मा भूदिति वार्तिके ग्रहणम्। तत्र किमस्ति, यदि उणादिसूत्रेण तत्र यदि सिद्धता भवति चेदपि तर्हि तत्र किं भवति, तच्छीलादिषु अर्थेषु तृन् इति सूत्रेण एतस्य किप् प्रत्ययस्य बाधा भवितुम् अर्हति। तन् मा भूदिति, तत्र तृणा बाधा मा भूदिति वार्तिके अत्र ग्रहणं कृतम् इत्यर्थः। अन्यथा केवलम् उणादिसूत्रेण विधीयते चेदपि तत्र किं भवितुम् अर्हति, तृन् इति प्रत्ययेन किप् प्रत्ययस्य बाधा भवितुम् अर्हति। तन्मा भवतु इति कृत्वा अत्र विशेषविधिना वार्तिके तत्र तृणा बाधा मा भूतिति वार्तिके ग्रहणं कृतम् इति तस्य विवरणम्। अन्यथा उणादिसूत्रेण तत् कार्यं सिद्धमासीत् इति आशयः। तथापि वार्तिके ग्रहणं कृतं, तस्य लाभः कः इत्युक्ते किप् प्रत्ययस्य तृन् प्रत्ययेन बाधा न भवति इत्याशयः। तच्छीलकेषु वासरूपविधिः नास्ति इति नियमः। अर्थात् तच्छीलकेषु वासरूपविधिः न भवति इति अस्ति नियमः, परन्तु सः नियमः प्रायिकः नियमः इत्यपि वयं जानीमः। एतद् भवन्तः स्मरन्ति, वासरूपो अस्त्रियां तच्छीलकेषु वासरूपविधिः नास्ति, परन्तु सः प्रायिकः। एतत् त्रयं सर्वदा स्मरणीयं, सर्वदा एतत् महत्त्वपूर्णविषयः। तेन अत्र तृणा बाधा मा भूदिति वार्तिके ग्रहणम् इति उक्तं। तावदेव वक्तव्यमस्ति। उदाहरणानि पश्यामः। वचि इति प्रथमं। वक्ति इति अस्ति खलु, वक्ति तच्छीला, यस्य स्वभावः अस्ति, वक्तुं स्वभावः अस्ति, सर्वदा वदति इत्यर्थे वाक् इति कस्यचित् विशेषणमस्ति। वाक्, वाक् इत्युक्ते वक्तीति वाक्, तद् वाक् नास्ति, वाणी वाक् नास्ति, वक्ति इति वाक्। तत्र कः धातुः अस्ति, वच परिभाषणे। वच, वच धातोः कः अर्थः, परिभाषणमित्यर्थः। वच धातु परिभाषणे, वच परिभाषणे
वच परिभाषणे इति धातुः वचति वक्ति वाचयति वचति परिभाषणे वाचयतः वचन्ति वाचयते इत्यादि उदाहरणानि भवन्ति वच वच धातोः तत्र किं भवति प्रक्रियां पश्यामः क्विप् प्रत्ययः वच वच धातोः क्युप् प्रत्ययः सर्वलोपी भवति चेत् किं भवति वच इत्येव भवति तत्र प्रत्ययलोपे प्रत्ययलक्षणं तत्र किं भवितुम् अर्हति सम्प्रसारणं भवितुम् अर्हति वचस्वपि यजादीनां वचस्वपि यजादीनां वचिस्वपि यजादीनां किति इति सूत्रेण तत्र सम्प्रसारणं भवितुम् अर्हति परन्तु अनेन वार्तिकेन असम्प्रसारणं विहितमस्ति अत्र सम्प्रसारणं न भवति कारणं तत् पूर्वमेव मया उक्तं तत्र चत्वारः विषयाः भवन्ति क्वचित् दीर्घः क्वचित् असम्प्रसारणं क्वचित् धातोः द्वित्वं क्वचित् ह्रस्वः एतत् सर्वम् एतस्य वैशिष्ट्यं दृश्यते इत्यनेन तर्हि अत्र किं न भवति अत्र सम्प्रसारणं न भवति चेत् तत्र किं भवति धातोः दीर्घः भवति तदपि अस्ति वैशिष्ट्यं धातोः दीर्घः भवति असम्प्रसारणं भवति तर्हि धातोः दीर्घः भवति चेत् वा इति भवति वाच इति भवति सम्प्रसारणं न भवति तर्हि वाच इति तिष्ठति तस्मात् किं भवति प्रथमा एकवचने सुप्रत्ययस्य लोपः भवति चेत् वाच इत्येव भवति वाच इति तिष्ठति चेत् तत्र चोः कुः इति कुत्वं भवति चोः कुः इति कुत्वं भूत्वा किं भवति वाक् इति रूपं वाक् इति भवति वाक् चोः कुः इति कुत्वं भूत्वा वाक् इति भवति एवं वाक् वाचौ वाचः इति सिद्धरूपं भवति वाक् वाचौ वाचः इति भवति एवं तत् प्रथमम् उदाहरणं वक्ति इति वाक् नेक्स्ट अग्रिमम् उदाहरणं किमस्ति दीर्घं सूत्रमस्ति बहूनि उदाहरणानि सन्ति पृच्छति इति प्राट् यः वारं वारं पृच्छति प्रश्नः यस्य स्वभावः अस्ति सः प्राट् इत्युक्ते यः पृच्छति वारं वारं प्रच्छ धातु अस्ति प्रच्छ धातु कस्मिन् अर्थे भवति ईप्सायाम् प्रच्छज्ञीप्सायाम् इति भवति खलु धातु एकवारं प्रच्छज्ञीप्सायां पृच्छति पृच्छतः पृच्छन्ति इति वयं जानीमः तत्र पृच्छति इति पृच्छज्ञीप्सायां केवलं धातुं दर्शयितुम् अहम् एतत् दर्शितवान् तत्र पश्यतु पृच्छति इति अस्ति तत्र पृच्छ इति अस्ति मूलतः प्रच्छ इति अस्ति तत्र एक चकारः अन्तः जातः अधिकं दृश्यते तत्र छेच इति सूत्रेण तुकागमः भवति तुकागमः भूत्वा पृच्छति इति भवति मूलधातु तत्र तुकागमः नास्ति पृच्छ इत्येव अस्ति अस्मिन् धातौ औपदेशिकस्वरूपे केवले चकारः विद्यते परन्तु प्रक्रियायां नित्यं छेच इत्यनेन तुकागमं कृत्वा ततः स्युत्वे कृते पृच्छ इति दृश्यते इति धातु भवति
प्रच्छ इति भवति। प्रक्रियां पश्यामः। प्रच्छ धातु, प्रच्छ धातोः किप् किप् भवति। किप् सर्वलोपी अस्ति, सर्वलोपी अस्ति इति कृत्वा किं भवति, प्रच् इत्येव भवति, तस्मात् सुप्रत्ययः। रैट्। तर्हि अग्रे अग्रे किं भवति, तत्र सर्वापहारी अस्ति, तत्रापि एवमस्ति, सम्प्रसारणं भवितुम् अर्हति खलु। ग्रहिज्यावचि इति सूत्रेण तत्र सूत्रेण किं भवितुम् अर्हति, सम्प्रसारणं भवितुम् अर्हति। केन सूत्रेण, गृहीत्या वै व्यधिवृष्टि विजति वृच्छति पृच्छति वृज्जति नामिति च। तर्हि तत्र परन्तु अनेन अनेन वार्तिकेन तत्र असम्प्रसारणम्, असम्प्रसारणस्य अभावः, धातोः दीर्घः, सुप्रत्ययस्य लोपः। तर्हि किं भवति, प्रच्छ इत्येव न दीर्घः भवति, अत्र दीर्घः दीर्घः अपि अस्ति, दीर्घः अपि अस्ति। तर्हि प्राच्छ इति भवति, सम्प्रसारणं न भवति, धातोः उपधायाः दीर्घः भवति, धातोः उपधायाः दीर्घः भवति चेत् प्राच्छ इति भवति। तत्र च्वोः षूडनुनासिके इति सूत्रेण शकारादेशः भवति, तुक् सहित चकारस्य, तुक् सहित चकारस्य शकारादेशः भवति, केवलं चकारस्य न भवति। कारणम् आगमः यदागमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति परिभाषा। तर्हि तस्य तु अवयवः एव अस्ति, अवयवः एव अस्ति। तेन कारणेन यदा तत्र छकारस्य स्थाने शकारादेशः भवति चेत् तद् तुकागमयुक्तछकारस्य स्थाने एव भवति। तेन किं भवति, किं भवति, श इति भवति खलु, प्राश् इति भवति। चकारसहित चकारस्य स्थाने किं भवति, तत्र क्षुभोः षूडनुनासिके इति सूत्रम्। एतत् सूत्रमपि अस्माभिः पूर्वं पठितमस्ति। क्षुभोः षूडनुनासिके इति सूत्रेण शकारादेशः भवति, शकारादेशः भवति। प्राश् इति भवति, प्राश् इति भवति चेत् शकारस्य स्थाने पुनः शकारादेशः भवति। किं, व्रश्च ब्रश्च सृज मृज यज राज ब्राज चशां शः इति सूत्रम्। एतत् सूत्रमपि अस्माभिः पूर्वं चर्चितं सूत्रं। येन व्रश्च ब्रश्च सृज मृज यज राज भ्राज चशां शः इति सूत्रेण तत्र षकारस्य स्थाने षत्वं भवति। षत्वं भवति चेत् किं भवति, प्राश इति भवति, प्राश इति भवति। अग्रे जलां जशुन्ते इत्यनेन जष्टुम्, जलां जशोन्ते इति सूत्रेण जस्त्वं भवति। जस्त्वं भवति चेत् किं भवति, प्राड्, वावसाने कर्तव्यं, प्राड्। जलां जशोन्ते इति तत्र किं भवति, प्राड् इति भवति। स्पष्टं, प्राड् इति भवति। तत्र वावसाने इति सूत्रेण तत्र चर्त्वं भवति वैकल्पिकं। तत्र चर्त्वं वैकल्पिकं भवति चेत् तत्र किं भवति, प्राट् इति भवति, प्राट्। किञ्चित् दीर्घा प्रक्रिया अस्ति, पुनरेकवारं पश्यतु। तत्र धातु प्रच्छ धातु किप् प्रत्ययः, सर्वापहारी किप् प्रत्ययस्य लोपः, प्रच्छसु, प्रच्छसु इति स्थिते तत्र सम्प्रसारणं भवितुमर्हति, सम्प्रसारणनिषेधः, धातोः दीर्घः, प्राच्छ सुप्रत्ययस्य लोपः, च्वोः षूडनुनासिके इति सूत्रेण शकारादेशः, तुक् सहित चकारस्य स्थाने शकारादेशः, प्राश, जलां जशोन्ते इति जस्त्वं, तर्हि प्राश नै किं भवति, रसप्रश्न इति सूत्रेण तत्र षत्वं, तर्हि प्राश, जलां जशोन्ते इति सूत्रेण तत्र जस्त्वं,
प्राड् भावसाने इति सूत्रेण विकल्पेन तत्र चर्त्वं तर्हि प्राट् इति रूपं भवति। चर्त्व अभावपक्षे प्राड् इति रूपं भवति। प्राट् प्राड् प्राटौ प्राडौ प्राडः इति सिद्धरूपं भवति। कथं सिद्धरूपं भवति? प्राट् प्राड्, प्राशु प्राशः, प्राशो प्राशः इति सिद्धरूपं भवति। तावदेव। अग्रिमम्। तर्हि अत्र यदा सर्वं जातं वक्ति इति वाक् पृच्छति इति आयतं स्तौति इति आयतस्तुः। आयतं स्तौति, आयतपूर्वकस्तु धातु। आयतम् इत्युक्ते विस्तरेण विस्तरेण यः स्तुतिं करोति आयतं स्तौति। आयतं स्तौति इत्युक्ते विस्तरेण यः स्तवनं करोति स्तुतिं करोति सः आयतस्तु इति अस्ति। तत्र किं किं भवति इति पश्यामः। आयतशब्दः, आयतशब्दाद् आयत इति पूर्वपदं स्तु धातु। स्तु स्तवने वयं जानीमः। स्तुतौ इति अस्ति। स्तौति, स्तव स्तवीति स्तौति स्तुतः स्तुवीतः स्तुवन्ति इति सिद्धरूपं किञ्चित् विचित्रं सिद्धरूपमस्ति। एकवारं स्मरणं करणीयं योग्यमस्ति। स्तौति स्तुवीतः स्तुवन्ति स्तौषि स्तुतः स्तुता स्तौमि स्तुवः स्तुवः स्तुते स्तुवाते इति सिद्धरूपं तत्रापि अस्ति। आत्मनेपदी स्तुते स्तुवीते स्तुवादे स्तुवते स्तुषे स्तुवीशे स्तुवाते स्तुवद्वे स्तुद्वे स्तुविद्वे स्तुवे स्तुवहे स्तुवीवहे स्तुमहे स्तुवीमहे इति सिद्धरूपमस्ति। किमस्ति? आयतं कथं भवति? आयतस्तु इति भवति खलु। आयतस्तु इति अस्ति। आयतस्तु इति अस्ति। आयत इति शब्दः आयत प्लस स्तु आयतस्तु। अत्र किं किं भवितुमर्हति? किप् आयतस्तु किप् सर्वापहारी अस्ति। सर्वापहारी अस्ति तेन किप् प्रत्ययः भवति। सर्वापहारी अस्ति आयतस्तु इति भवति। तत्र दीर्घः विधीयते, धातोः दीर्घः विधीयते वार्तिकेन। वचि प्रच्छायतस्तु इति वार्तिकेन किं भवति? आयतस्तु इति दीर्घः विधीयते। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे आयतस्तुः इति सिद्धरूपं। आयतस्तुः इति। आयतस्तुः इति तेन विस्तरेण यः स्तवनं करोति स्तुतिं करोति सः आयतस्तुः इति अस्ति। आयतस्तुः इति अस्ति। तर्हि एतावदेव तत्र वक्तव्यमस्ति। अग्रे अग्रिमं किमस्ति? कटं प्रवते कटप्रूः। कटं प्रवते इति कटप्रूः इत्युक्ते किं, कः अर्थः? कटप्रवते इति यदा
यदा यदा कटनिर्माणं करोति, बुन्ना, चटाई बुनने वाला, बुनाति, प्रवते इति, बुनाति इति क्रियापदं नास्ति, बुन्ना इति हिंदी भाषायाम् अस्ति इति कृत्वा उक्तवान्। तथा महोदयः बुनाति इति उक्तम् इति अग्रे प्रयोगं न करोतु, तथा प्रयोगः नास्ति। कटं प्रवते, प्रवते इति वदति, चटाई बुन्ना, उसके लिए प्रवते इति शब्दः अस्ति, प्रवते इति शब्दः अस्ति। कटं प्रवते इति कटप्रूः इति शब्दः। तत्र कटपूर्वक, तत्र वस्तुतः मूलधातु पृङ् धातु अस्ति, पृङ् धातु, पृङ् गतौ। प र उ, कथं किमर्थं न भवति? पृङ्, पृङ् धातु अस्ति खलु, एतत् अस्ति। प्रवते, प्रवेते, प्रवन्ते, एतत् धातु अस्ति। प्रु इति धातु अस्ति। प्रवते, प्रवेते, प्रवन्ते, प्रवसे, प्रवेते, प्रवध्वे, प्रवे, प्रवावहे, प्रवामहे, पृङ्गतौ इति धातु अस्ति। परन्तु अत्र कटशब्देन सह तस्य योगः यदा भवति तदा अर्थभेदः भवति। तत्र कटप्रू इति कटनिर्माणं यः करोति तस्मिन् अर्थे कटप्रू इति भवति। कटशब्दात् पृङ् धातु प्रू इति अवशिष्यते। कट किती वाजले रे? कट किं भवति? प्रू, कटप्रू इति अस्ति, राइट? कटप्रू इत्यस्मात् किप् प्रत्ययः सर्वलोपी तत्र एवं भवति, कटप्रू इति। तत्र किं भवति कटप्रू इत्यस्य? दीर्घः। दीर्घः विधीयते वार्तिकेन। दीर्घः भवति, राइट? कटप्रू किं जातम् एतत्? दीर्घः विधीयते, सर्वापहारी अस्ति, किप् तस्य लोपः भवति, पूर्णरूपेण तस्य लोपः भवति। कटप्रू दीर्घः भवति, दीर्घः भवति चेत् तत्र कटप्रू इति भवति, राइट? कटप्रू इति भवति, वार्तिकेन दीर्घः भवति, दीर्घः भवति चेत् कटप्रू इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे अनन्तरं विसर्गे तत्र कटप्रू इति रूपं भवति। कटप्रू इति भवति, राइट? एवं सिद्धरूपं भवति। कटप्रूः, कटप्रुवौ, कटप्रुवः इति सिद्धरूपं भवति। कटप्रूः, कटप्रुवौ, कटप्रुवः इति सिद्धरूपं भवति। जूः, जूः इति उक्तः अस्ति। जूः इति पुनः चर्चा करणीया नास्ति,
तदितः पूर्वम् अस्माभिः चर्चितं जुः उक्तः। श्रीः श्रयति हरिम् इत्यर्थे श्रीः इति प्रयोगः। हरिं यः आश्रयते इत्यर्थे श्रीः इति प्रयोगः अस्ति। तत्र किमस्ति? श्रयति हरिं सा श्रीः इति अस्ति। लक्ष्मी इत्यर्थः। श्रृण्यसेवायाम् इति धातु। एतदेव अस्ति धातु। श्रयते श्रयति श्रयतः श्रयन्ति इत्यपि रूपमस्ति। श्रयते श्रयेते श्रयन्ते इत्यपि रूपमस्ति। उभयपदी अस्ति श्रृण्य धातु। ञित् अस्ति खलु? ञित् अस्ति स्वरितञित् कर्तृभिप्राये क्रियाफले श्रृण्य। तर्हि तेन कारणेन अत्र श्री इति धातु अस्ति। श्री इति धातु। श्री इति धातोः किप् प्रत्ययः। श्री इति धातोः किप् प्रत्ययः। अनन्तरं किं भवति? किप् प्रत्ययस्य आलोपः भवति। धातोः दीर्घः भवति। धातोः दीर्घः भवति चेत् श्री इति भवति। तस्मात् सुप्रत्ययः। सुप्रत्ययस्य किं किं भवति? ऋत्वे विसर्गे तत्र किं रूपं भवति? श्री इति रूपं भवति। एवं सुप्रत्यय ऋत्वे विसर्गे श्रीः इति रूपं भवति। तर्हि तावदेव एतस्मिन् विषये वक्तव्यमस्ति। एतावत् सूत्रविवरणं तत्र समाप्तं। तदनन्तरम् इदानीं वार्तिकद्वयमस्ति। द्युति गमि जुहोतीनां द्वे च इति अहम् उक्तवान्। कुत्रचित् धातोः द्वित्वं भवति इति उक्तमस्ति। कुत्रचित् ह्रस्वः भवति इत्यपि अस्ति। तर्हि धातोः द्वित्वस्य एकं वार्तिकं तत्र अस्ति। द्युति गमि जुहोतीनां द्वे च इति वार्तिकम्। तत्र किमस्ति? किं किमस्ति इति पश्यतु एकवारं। के के धातवः? द्युत गम अनन्तरं हु धातु। हु धातु। द्युत धातु गम धातु हु धातोः किप् प्रत्ययः भवति। तेन सह धातोः द्वित्वमपि विधीयते। धातोः द्वित्वमपि विधीयते। तेन किं भवति? दृशिग्रहणाद अभ्याससंज्ञापि भवति। तस्य सूत्रे दृशिग्रहणं कृतमस्ति। अन्येभ्योऽपि दृश्यते इति। तेन द्वित्वं भवति। तत्र षष्ठादित्व अष्टाध्यायी छठवाध्याय में तत्र षष्ठाध्याये यदा द्वित्वं भवति खलु तादृशद्वित्वं तत्र अभ्याससंज्ञा अत्र न भवितुमर्हति। परन्तु अन्येभ्योऽपि दृश्यते इति सूत्रेण अत्र दृश्यते शब्दग्रहणेन अत्र किमपि भवति? द्वित्वमपि भवति। द्वित्वस्य अनन्तरं तस्य अभ्याससंज्ञापि भवति इति एतस्य लाभः। दृश्यते इत्यनेन द्वित्वमपि भवति अभ्याससंज्ञापि भवति इति। तदेव दृशिग्रहणात् अभ्याससंज्ञा इति उक्तम्। दृशिग्रहणात् अभ्याससंज्ञा। तत्र दृशिग्रहणस्य अयं लाभः। तत्र धातोः द्वित्वमपि भवति। तेन सह पूर्वाभ्यासः इति तत्र अभ्याससंज्ञा अपि भवति एतेन कारणेन इति अस्माभिः इतः ज्ञातव्यं। तर्हि अत्र किं किं ज्ञातव्यं? क्विप्, क्विपः सर्वापहारः, धातोः द्वित्वं, तदनन्तरम् अभ्याससंज्ञा च। एतावत् अस्य वैशिष्ट्यं। द्युति गमि जुहोतीनां द्वे च इति वार्तिकम्। विषयत्रयं स्मर्तव्यं। क्विप्, धातोः द्वित्वम्, अभ्याससंज्ञा च। एतावत् मनसि निधाय वयं प्रक्रियां कर्तुं शक्नुमः। दिद्युत्
इति प्रक्रिया अस्ति। द्विद्वित् देदीप्यमानम् इत्यर्थे द्विद्वित् इति शब्दः। देदीप्यमानम् इत्यर्थे अयं शब्दः भवति। कः शब्दः? द्विद्युत्। धातु किं भवति? द्युतदीप्तौ। प्रसिद्ध धातुः अस्ति द्युत दीप्तौ इति धातुः अस्ति। पश्यतु, द्योतते इतः पूर्वं वयं ह्यः अपि दृष्टवन्तः। द्युतधातुक्यः विद्युत् इति शब्दं वयं दृष्टवन्तः ह्यः। तर्हि अत्र द्युतधातोः प्रक्रियां पश्यामः। द्युत् हिप् हिप् प्रत्ययस्य सर्वावहारः। तर्हि द्युत् तस्य द्वित्वं सत्यं। द्युत् द्युत् इति द्वित्वं भवति। तद् वार्तिकस्य एतद् द्वित्वं भवति। द्युत् द्युत् इति भवति। द्वितीय द्वितीय इति भवति चेत् किं भवति अग्रे? अभ्याससंज्ञा। अभ्याससंज्ञा भवति चेत् हलादिशेषः भवति। तर्हि द्युत द्युत इति भवति। तत्र किं भवति? द्युति स्वाप्योः सम्प्रसारणम् इति सूत्रेण अभ्यासयकारस्य सम्प्रसारणं भूत्वा इकारः भवति। सम्प्रसारणाच्च इति सूत्रेण तत्र पूर्वरूपे एकादेशः अपि भवति। तर्हि किं भवति? तर्हि कथं भवति? पश्यामः। द इति अस्ति एव। यकारस्य स्थाने किं भवति? इकारः। इकारः भवति। उकारः तु अस्ति एव। हलादिशेषः अस्तु, तकारः गतः। तदनन्तरं पूर्वरूपं एवं भवति। सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपे एकादेशः। तर्हि किम् अवशिष्यते? द इ अनन्तरं द्युत् इति भवति। मिलित्वा दि द्यु त इति प्रातिपदिकं भवति। राइट? प्रातिपदिकम् अभवत् दिद्युत् इति प्रातिपदिकं भवति। दिद्युत्। तत्र एकं सूत्रं द्युति स्वाप्योः सम्प्रसारणम् इति सूत्रं स्मरतु। एतत् अत्र सम्प्रसारणं विहितमस्ति। सम्प्रसारणविधायकं सूत्रमस्ति। तद् इतः पूर्वम् अस्माभिः चर्चितं नास्ति इति मन्ये। तस्मादेव एकवारम् अहं दर्शयामि। द्युति स्वाप्योः सम्प्रसारणम् इति अस्ति सूत्रम्। द्युति स्वापि इत्येतयोः अभ्यासस्य सम्प्रसारणं भवति इति। विदिद्युते इति उदाहरणम्। एतत् सूत्रम् एकवारं स्मरतु। कारणम् एतत् अस्माकं चर्चायाम् इतः पूर्वम् आगतं नास्ति। तेन कारणेन एतद् एकवारं नोट् कृत्वा स्थापनीयं भवति। तेन द्युतिस्वाप्योः सम्प्रसारणम् इति सूत्रेण अत्र किं भवति? अत्र एतत् सम्प्रसारणम् अभवत्। द अनन्तरं दकार उत्तर यकारस्य सम्प्रसारणम् अभवत्। द्युत इत्यत्र दकार उत्तर यकारस्य सम्प्रसारणम् अभवत्। तर्हि द इ उ द्युत् इति रूपं भवति। राइट? द्युत् इति भवति। द्युत् इति स्थिते तस्मात् पुनः किं भवति? सुप्रत्ययः भवति। सुप्रत्ययस्य तत्र लोपे हल्यादिलोपे द्विद्वित् इति सिद्धरूपं भवति। द्विद्युत् द्विद्युतौ द्विद्युतः इति सिद्धरूपं भवति। द्विद्युत् द्विद्युतौ द्विद्युतः इति तत्र सिद्धरूपं भवति। तावदेव तत्र वक्तव्यमस्ति। इति द्युत् धातोः विषयः समाप्तः। नेक्स्ट अस्ति गम धातु। गम धातोः अपि एवमेवं भवति।
गम धातु गम्लगतौ वयं जानीमः धातुपरिचयः अस्माकम् अस्ति गम धातु किप्प किप्प लोपः भवति गम धातु द्वित्वं भवति गम गम इति भवति अग्रे प्रक्रियां भवन्तः वक्तुं शक्नुवन्ति हलादिशेषः हलादिशेषे ग गम इति भवति तदनन्तरं किं भवति ग गम इति भवति कुः शुः इति सूत्रेण चुत्वं भवति चुत्वं भवति चेत् ज अनन्तरं ग म इति भवति रैट् ज ग म इति भवति तदनन्तरं किं भवति गमः गमः क्वौ इति सूत्रं भवति गमः क्वौ इति सूत्रमस्ति गमः क्वौ इति सूत्रेण तत्र किं भवति मकारस्य लोपः भवति मकारस्य लोपः भवति चेत् किं भवति जग इति भवति सूत्रं स्मरतु एकवारं गमः क्वौ इति भवति गमः क्वौ इति भवति गमः क्वौ इति भवति क्युप् अस्ति पित् अस्ति इति कृत्वा तत्र किं भवति ह्रस्वस्य इति कृति तुक् इति सूत्रेण तत्र तुकागमः भवति तुकागमे अनुबन्धलोपे जगत् इति भवति तुकागमे अनुबन्धलोपे त इति अवशिष्येत जगत् इति भवति तत्र सुप्रत्ययः सुप्रत्ययस्य लोपे जगत् इति भवति निरन्तरं गमनशीलः इत्यर्थः जगत् इत्युक्ते निरन्तरं गमनशीलः इत्यर्थे जगत् इति शब्दः जगत् जगतौ जगतः जगत् जगतौ जगतः इति सिद्ध्यति तावदेव तत्र विवरणमस्ति तर्हि दृशिग्रहणादभ्याससंज्ञादिद्युज्जगत् जुहोतेः दीर्घश्च इति भवति भूधातोः दीर्घः अपि भवति तत्र जुहुः इति सिद्धरूपमस्ति भूधातु दीर्घः अपि भवति होमशीलः यस्य होमं करोति इति हु दानादनयोः इति धातुः अस्ति खलु कः धातुः अस्ति हु दानादनयोः आदाने च हु इति जुहोति यदा वयं जानीमः हु दानादयोः आदाने च इति अस्ति एतस्य प्रक्रियामपि वयं शीघ्रं समापयामः तत्र कथं भवति भवन्तः शीघ्रं वदन्ति चेत् शीघ्रं समाप्तं भवति हु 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 अस्ति तत्र किमस्ति एतत् किप् अस्ति किप् लोपः जातः तद् भवन्तः स्मरन्तु तत्र पुनः किप् लोपः जातः अभ्याससंज्ञा भवति अभ्यासहकारस्य कुहुश्चुः इति सूत्रेण चुत्वं भवति चेत् किं भवति एवं भवति चुत्वं भवति चेत् एवं भवति अभ्यासे चर्चा इति तत्र किं भवति जस्त्वं भवति चेत् जु अनन्तरं हु भवति दीर्घः भवति खलु अत्र धातोः दीर्घः अपि विहितः अस्ति तेन कारणेन किं भवति जुहु इति मिलित्वा किं भवति जुहु इति मिलित्वा भवति तस्मात् सुप्रत्ययः ऋत्वं तदनन्तरं विसर्गः तर्हि किं रूपं भवति जुहु होमशीलः इत्यर्थः होमशीलः यस्य होमं कर्तुं शीलमस्ति सः
होमशीलः इति तदपि अभवत्। तावत्पर्यन्तम् अभवत्। इदानीम् इतोपि तत्र दृभये इति अस्ति एकधातु, तदनन्तरं दीर्यति दृदृत् इति ध्यायतेः सम्प्रसारणा च एतत् वयं श्वः पश्यामः। तत्र इदानीं सूत्रम् अस्माकं 58 सूत्रं समाप्तं। 58 सूत्रं समाप्तम् इत्युक्ते 59 60 9 सूत्राणि सन्ति अस्मिन् प्रकरणे इतोपि। एतत् प्रकरणं समाप्तिप्रायः। अर्थात् महान्तं यज्ञम् अत्र समाप्तं भवति। पश्यतु 67 कर्तरि चर्षिदेवतयोः इति सूत्रेण सह पूर्वकृदन्तप्रकरणं समाप्तं भवति। भवताम् इम्यूनिटी बहु सम्यक् अस्ति। 17-20 पर्यन्तं जनानाम् इम्यूनिटी चेक् अभवत्। भवतां कोरोना इत्यादिकं न भवति। भवतां स्ट्राङ्ग् अस्ति भवन्तः। अस्तु, वयमत्र अत्र समापयामः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।